ॐ मुनित्रयं नमस्कृत्य सुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् 12 पाठे तत्र अस्माभिः तद् चतुर्थीविभक्तिविषयमादाय एव आदौ रुच्यर्थानां प्रियमाणः इति अस्मिन् सूत्रे केचन विचाराः तत्र पठिताः। तत्र हरिः भक्तिम् अभिलषति इत्यत्रापि भक्तेः प्रीतिविषयत्वात् सम्प्रदानत्वं स्यात्। भक्तेः प्रीत्याश्रयत्वात् सम्प्रदानत्वं स्यात्। अतः तत्र मूले उक्तम् अन्यकर्तृकः अभिलाषः रुचिः। नाम अत्र रुचिः एकः अभिलाषविशेषः, सः अन्यकर्तृकः भवति इति। अतः अन्यः कर्ता यस्य अभिलाषस्य तादृशी कर्तृरूपा अत्र भक्तिः भवति। हरिनिष्ठप्रीतेः भक्तिः अत्र कर्त्री भवति इत्युक्तम्। एवं खलु। अतः हरिः भक्तिम् अभिलिषति इत्यादिषु सम्प्रदानत्वं न भवति इति तत्र प्रतिपादितं। तदनन्तरं प्रत्युदाहरणं दृष्टं। प्रीयमाणः किं देवदत्ताय रोचते मोदकः पथि इति दृष्टं। तत्र प्रीयमाणः देवदत्तः वर्तते, न तु पन्थाः। अतः तत्र पन्थाः इत्यस्य तत्र सम्प्रदानत्वं यथा न स्यात् तदर्थं प्रीयमाणः इत्युक्तम्। ततः श्लाघनं स्थास्मां जीप्स्यमानः इति सूत्रं पठितं। सूत्रस्य अर्थः दृष्टः। येषां प्रयोगे बोधयितुम् इष्टः सम्प्रदानं स्यात् इति। नाम येषां प्रयोगः, नाम अत्र श्लाघादयः यद्धातवः सन्ति एतेषां धातूनां प्रयोगे इति। ततः तत्र गोपी स्मरात् कृष्णाय श्लाघते हनुते तिष्ठते शपते वा इति तत्र अस्माभिः एकेन वाक्येन एव तत्र उदाहरणानि इमानि दृष्टानि। ततः तत्र अग्रे पठनीयं वर्तते। अत्र नैव ततः पूर्वं तु अस्माभिः सत्यं श्लाघनं स्थास्मां जीप्स्यमानः सत्यम्। अस्य इमानि उदाहरणानि दृष्टानि। एवं प्रत्युदाहरणं दृष्टं। किं जीप्स्यमानः इति नोच्यते यदि तर्हि का समस्या इति चेत् देवदत्ताय श्लाघते पथि। अत्रापि तदेव प्रीयमाणः इति वदेव जीप्स्यमानः एव सम्प्रदानत्वं भजते। अतः पन्थाः जीप्स्यमानः न भवति इति कृत्वा तत्र सम्प्रदानत्वमपि तस्य न भवति इति पठितं। ततः अनन्तरं तत्र सूत्रम् अग्रे पठितं। धारेरुत्तमर्णः इति। सूत्रस्य अर्थः दृष्टः। धारयतेः प्रयोगे उत्तमर्णः उक्तसंज्ञः स्यात् इति। ततः भक्ताय धारयति मोक्षम् इति उदाहरणं पठितं। तत्र उत्तमर्णः किं देवदत्ताय शतं धारयति ग्रामे इत्युक्तम्।
उत्तमवर्णः देवदत्तः अस्ति न तु ग्रामः अस्ति इति कृत्वा ग्रामस्य तत्र सम्प्रदानत्वं न भवति। यदि तु उत्तमवर्णः इति नोच्येत तर्हि उत्तमवर्णः नास्ति तस्यापि धारेः योगे सति ग्रामस्य सम्प्रदानत्वं स्यात्। ततः चतुर्थी स्यात् देवदत्ताय शतं धारयति ग्रामाय इति अनिष्टं रूपं स्यात्। तदनिष्टं रूपं यथा न स्यात् तदर्थं प्रकृते तत्र उत्तमवर्णः इति सूत्रे उच्यते। तदनन्तरम् अस्माभिः सूत्रं पठितं स्पृहेरीप्सितः। अस्य सूत्रस्य अर्थः दृष्टः। स्पृहयतेः प्रयोगे इष्टः सम्प्रदानं स्यात् इति। स्पृहयतेः प्रयोगे यः इष्टः भवति तस्य सम्प्रदानसंज्ञा भवति इति। तत्र पुष्पेभ्यः स्पृहयति इति उदाहरणं दृष्टं। तत्रैव ईप्सितः किम् इति प्रत्युदाहरणविचारः कृतः। नाम पुष्पेभ्यः वने स्पृहयति, वनम् ईप्सितं न वर्तते, अतः तस्य सम्प्रदानत्वं न भवति। ईप्सितमात्रे एषा संज्ञा इति उक्तम्। ईप्सिततमत्वं यदा विवक्षितं भवति अर्थात् प्रकर्षविवक्षा अर्थात् आधिक्यविवक्षा यदा भवति तदा तु परत्वात् कर्मसंज्ञा एव तत्र भवति। पुष्पाणि स्पृहयति इति तत्र कर्मत्वमेव भवति इति उक्तम्। ततः अग्रे सूत्रम् अस्माभिः पठितं। तत्र क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रति कोपः इति सूत्रं तत्र पठितुम् आरब्धम्। अत्र क्रमशः धातवः पठिताः, यथा क्रुधधातुः, द्रुहधातुः, क्रुध द्रुहेर्ष्या तत्र ईर्ष्य इति धातुः, एवं खलु असूय इति धातुः च। क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रतिकोपः। सूत्रार्थः दृष्टः। क्रुधाद्यर्थानां प्रयोगे यं प्रतिकोपः सः उक्तसंज्ञः स्यात् इति। तस्य उक्ता संज्ञा, उक्ता का संज्ञा? सम्प्रदानसंज्ञा भवति इति तत्र उक्तम्। तत्र हरये क्रुध्यति इति एकमेव उदाहरणम् अस्माभिः एतावता चर्चितं वर्तते। नाम हरिः यः अस्ति तं प्रति कोपं करोति, कः? रावणादिः इति तत्र भावः। तत्र विशेषेण व्याख्यात्रा अपि अस्य उदाहरणकथनवेलायाम् उक्तम्। हरिविषयकं कोपं करोति इत्यर्थः इत्युक्तम्। इति एतावान् विशेषः अस्माभिः गते पाठे पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः कथमासन् इति सकृत् द्रष्टव्यं वर्तते। क्रुधद्रुह क्रुधाद्यर्थानामिति क्रुधक्रोधे, द्रुहद्रोहे, शन्विकरणम्, ईर्ष ईर्ष्यायां, शब्दिकरणः, असूय उपतापे, कण्वादिः, येषाम् अर्थाः एवार्थाः येषामिति विग्रहः, हरये क्रुध्यतीति रावणादिः इति शेषः, हरिविषयकं कोपं करोति इत्यर्थः, घातेच्छा समनीयतः चित्तवृत्तिविशेषः कोपः, अकर्मकत्वात् षष्ठी प्राप्ता इति एतावान् विशेषः गते पाठे श्रुतः।
एतावत्पर्यन्तः व्याख्यायाश्च भागः गते पाठे पठितः। अयम् अस्माकं क्रमे तत्र 22तमः पाठः कारकप्रकरणस्य सम्पन्नः। अधुना तावत् 23तमः पाठः कारकप्रकरणस्यास्य अस्माकं क्रमे आरब्धो भवति। तत्र दृश्यतीति इति अग्रे पठनीयं वर्तते। नाम तत्र क्रुधधातोः योगे तु वाक्यं दृष्टं, हरये इति सर्वत्र योजनीयं। हरये दृश्यति। व्याख्याता कथयति कोपात् हरिविषयकम् अपकारं करोति इत्यर्थः। अपकारबुद्धिः द्रोहः भवति, एवं खलु। अत्रापि कथयति अकर्मकत्वात् षष्ठी प्राप्ता, एवं खलु। षष्ठी नाम तदेव सम्बन्धषष्ठीं पुरस्कृत्य षष्ठी अत्र प्राप्ता भवति। तच्च अग्रे पठिष्यते अस्माभिः। परन्तु एतेन सम्प्रदानसंज्ञा विधीयते, अतः हरये इति प्रयुज्यते। कोऽर्थः? अपकारो दुःखजनिका क्रिया, नाम दुःखं जनयति या क्रिया, सा क्रिया अपकारः भवति इति। सम्यक्। धात्वर्थोपसङ्ग्रहादकर्मकः, एकक्षणं, धात्वर्थोपसङ्ग्रहादकर्मकः इति कथयति। तत्र शब्दायतेर्न इत्यत्र पठितः खलु विचारः, तद्वद् अत्रापि द्रुह इति धातुः खलु। द्रोहे अथवा द्रुह जिघांसायां, हन्तुम् इच्छा जिघांसा, एवं खलु। तर्हि तत्र अपकारः दुःखजनिका क्रिया। तर्हि अत्रापि वस्तुतः कर्मणः प्रतीतिः जायते। द्रोहरूपस्य कर्मणः प्रतीतिः जायते, परन्तु तस्य कर्मणः धात्वर्थे एव उपसङ्ग्रहः भवति। धात्वर्थे एव उपसङ्ग्रहवशात् तत्र विभक्तिः, नाम अयं धातुः अकर्मक एव भवति इति भावः। अत एव तत्र अकर्मकत्वात् षष्ठी विभक्तिः प्राप्ता भवति। कथं प्राप्ता भवति तत् षष्ठी प्रपञ्चने अग्रे विस्तरेण ज्ञास्यते। ततश्च अग्रे वर्तते ईर्ष्यतीति। ईर्ष्यां करोति, एवं खलु। कथयति ईर्ष्या असहनं सोढुं न शक्यते। कस्यचित् उन्नतिं दृष्ट्वा वा तस्य सर्वविधं तत्र उत्तमानि कार्याणि सर्वविधानि दृष्ट्वा वा कथयति हरिं कोपान्न सहते इत्यर्थः। नाम सर्वत्र तत्र कोप एव कारणं भवति। हरिं कोपात् न सहते। कर्मणि द्वितीया प्राप्ता, तत्र कर्मणि द्वितीया प्राप्ता भवति, परन्तु एतत् सूत्रे ईर्षधातोः ग्रहणात् तत्र सम्प्रदानत्वमेव भवति तस्य, यं प्रति कोपः भवति। अतः सम्प्रदाने चतुर्थी विभक्तिः च भवति। ततः असूयति वा, मूले उक्तं खलु असूयति, हरये असूयति। वाक्यं तु इत्थमेव अस्ति, हरये असूयति। सम्यक्। कोऽर्थः? आदौ का नाम असूया इति कथयति। असूया गुणेषु दोषारोपः। कस्यचन गुणाः वर्तन्ते, तथापि तत्र गुणान् दृष्ट्वापि अन्विष्य दोषारोपणं यत् क्रियते सा असूया इत्युच्यते। ततः यथाविहितकर्माचारे दम्भाकृतत्वारोपणम् इति। नाम यथाविहितकर्माचारे, नाम धर्मशास्त्रादिषु अथवा वेदादिषु ग्रन्थेषु यथाविहितः वर्तते आचारः, तदनुसारं कर्माणि कोऽपि कुर्वन् वर्तते।
कथयति दम्भादिकृतत्वारोपणं नाम एतेन तु सम्यक् न कृतं दम्भं करोति पाखण्डं करोति इति एतादृशम् आरोपणं वृथा आरोपणम् असूया इत्युच्यते। कथयति इह कोपात् हरिं दुर्गुणं मन्यते इत्यर्थः एवं खलु। नाम हरिं दुर्गुणं नाम दुष्टाः गुणाः यस्मिन् तत्रापि कोपः एव कारणं वर्तते। अतः तत्र एवं रीत्या यं प्रति कोपः भवति तस्य सम्प्रदानसंज्ञा भवति, परन्तु एतेषां धातूनां योगे इति तु स्मर्तव्यम्। सम्यक्। तदनन्तरं यं प्रति कोपः किम् इति, यं प्रति कोपः इति यदि नोच्यते तर्हि किं क्रुधद्रोहेर्ष्यासूयार्थानाम् इत्येव यदि उच्येत तर्हि यत्र यं प्रति कोपः नास्ति तत्रापि केवलानाम् एतेषां धातूनां योगे सत्येव तत्र अनिष्टता भवति। नाम तत्रापि सम्प्रदानत्वं भविष्यति, सम्प्रदानत्वात् अनपेक्षिता चतुर्थी प्रसूता भविष्यति इति भावः। एवं खलु। तर्हि तत्र प्रत्युदाह्रियते मैनाम् अन्यो द्राक्षीरिति। एनां भार्यां न पश्येत् इत्येतदर्थं भार्यागुणेषु दोषारोपणं करोतीत्यर्थः। नात्र भार्यां प्रति कोपः, किन्तु परेण दृश्यमानां तान्न सहते इत्येव विवक्षितमिति बोध्यम्। एवं खलु। अत्र भार्यां प्रति कोपः नास्ति, परन्तु अन्यः तां न पश्येत्। मम सुन्दरी भार्या अस्ति, एतां कथं वा अन्यः पश्येत्, कुदृष्ट्या पश्येत् इति सूत्रान्न सहते। अतः अत्र भार्यां प्रति कोपः न भवति, परन्तु अन्यः एतां न पश्येत् इति एतां न सहते इति कृत्वा अत्र भार्यां प्रति वस्तुतः कोपः नास्ति इति कृत्वा भार्यायाः प्रकृते कर्मत्वमपि न भवति, क्षन्तव्यः सम्प्रदानत्वमपि न भवति। अतः कर्मत्वमेव भवति, भार्याम् ईर्ष्यति इत्यस्ति। मैनां द्राक्षीः, तत्र सर्वलकारापवादः लुङ् अस्ति। द्राक्षीः दृशिरप्रेक्षणे इति धातोः लुङ्लकारस्य मध्यमपुरुषस्य एकवचनं भवति, माङः योगे अडागमः न भवति इति किञ्चित् अस्माभिः मा भवान् प्रेदिधत् इत्यादिषु अपि श्रुतं। विस्तरेण तु तिङन्तेषु पठिष्यते। समीचीनं। ततः अत्र अग्रे तदेव सोऽयं विषयः व्याख्यातः स्पष्टीकृतः एव। नात्र भार्यां प्रति कोपः, किन्तु परेण दृश्यमानां तान् न सहते इत्येव विवक्षितमिति बोध्यम्। एवञ्च क्रोधद्रोहेर्षासूयानां कोपमूलकत्वे एव इदमिति भाष्ये स्थितं। द्रोहेर्षासूयार्थानां कोपमूलकत्वे एव इदं सूत्रं प्रवर्तते इति भावः इत्यस्ति। अग्रे कथयति व्याख्याता, मूले च के विचाराः सन्ति तान् पश्यामः। तत्रापि आदौ मूले किं कथयति इति पश्यामः। क्रोधो मर्षः नाम, क्रोधः नाम अमर्षः। अमर्षः नाम तदेव अक्षमा, असहिष्णुता तदुच्यते। अपि च द्रोहः अपकारः, येषु कः भेदः वर्तते तत् परिचाययन्नस्ति तं भेदं। क्रोधः अपकारः भवति। ईर्ष्या अक्षमा, असूया गुणेषु दोषाविष्करणं, तद्व्याख्यात्रापि उक्तमेव। द्रोहादयः अपि कोपप्रभवाः एव गृह्यन्ते, अतः विशेषणं सामान्येन यं प्रति कोपः इति। नाम अतः विशेषणं सर्वत्र उक्तं, नाम यं प्रति कोपः नाम क्रोधादयः एते कोपमूलकाः एव भवन्ति इति अभिप्रायः। व्याख्याता कथयति,
तथा च कुप्यति कस्मै इतः पूर्वं का पङ्क्तिः आसीत् आम् एवञ्च क्रोधद्रोहेर्ष्यासूयानां कोपमूलकत्वे एव इदं भाष्ये स्थितं नाम कोपमूलकत्वे एव इदं सूत्रं प्रवर्तते इति तत्र भाष्ये उक्तं वर्तते तथा च कथयति तथा च कुप्यति कस्मैचित् इत्यादि असाधु एव तन्न युज्यते चतुर्थी कुप्यति कस्मैचित् इति न युज्यते कुतः कोपस्य कोपमूलकत्वाभावात् नाम कोपः यः वर्तते सः कोपमूलकत्वं न भजते क्रुधार्थकत्वाभावाच्च अपि च क्रुधादीनां धातूनां ये तत्र अर्थाः उक्ताः सोऽपि अत्र नान्तर्भवति कुप्यति इत्यत्र प्ररूढकोप एव हि क्रोधः न हि अकुपितः क्रुध्यति इति भाष्यात् इति प्ररूढः कोपः एव प्रकृते क्रोधः इत्युच्यते अतएव भाष्ये तत्र उक्तं न हि अकुपितः क्रुध्यति न अकुपितः यः वर्तते सः न क्रुध्यति इति भाष्ये उक्तं वर्तते ततः क्रुधः अग्रिमं सूत्रम् अधुना पठनीयं वर्तते अस्मिन् सूत्रे तु एतावानेव विशेषः अत्र वर्तते अग्रे सूत्रं वर्तते क्रुधद्रुहोरुपसृष्टयोः कर्म इत्यस्ति सूत्रस्य पदच्छेदः आदौ द्रष्टव्यः तत्र क्रुधद्रुहोः इति षष्ठीविभक्तेः द्विवचनान्तं पदं भवति उपसृष्टयोः इति अपि द्वितीयाविभक्तेः षष्ठीविभक्तेः द्विवचनान्तं भवति क्रुधद्रुहोः इत्यपि षष्ठीद्विवचनान्तं वर्तते क्रुधश्च द्रुहश्च क्रुधद्रुहौ तयोः क्रुधद्रुहोः उपसृष्टयोः खलु एतदपि द्विवचनान्तमित्युक्तमेव कर्म इति प्रथमाविभक्तेः एकवचनान्तं भवति कारके इत्यनुवर्तते क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रतिकोपः इत्यस्मात् यं प्रतिकोपः इति च अनुवर्तते व्याख्याता कथयति उपसृष्टयोः इत्येतद् व्याचष्टे सोपसर्गयोः इति एतयोः कारकं सम्प्रदानं नैव क्षन्तव्यः सोपसर्गयोः अनयोः योगे क्रुधः अपि च द्रुः इति धातुद्वयम् उपसर्गसहितं यदि वर्तते क्रुधद्रुहोरुपसृष्टयोः कर्म एवं खलु सोपसर्गयोः अनयोः योगे यं प्रतिकोपः तत्कारकं कर्मसंज्ञं स्यात् यं प्रतिकोपः भवति तत्कारकं कर्मसंज्ञकं भवति इति खलु उपसर्गयोजनेन तत्र विभक्तिभेदः जायते कारकभेदः जायते एवं खलु तत्र कथयति सोपसर्गयोरिति पूर्वसूत्रापवादोऽयं व्याख्याता कथयति अयं प्राक्तनसूत्रेण यत् सम्प्रदानत्वं विधीयते तस्य सम्प्रदानत्वस्य एषः अपवादः वर्तते इति तत्र कथयति अग्रे हरेः क्रोधद्रोहोद्देश्यत्वात् हरेः क्रोधद्रोहोद्देश्यत्वाभावात् क्रियया यमभिप्रैति सम्प्रदानमिति सम्प्रदानत्वस्य न प्रसक्तिः नाम वार्तिकेनापि अत्र सम्प्रदानत्वं नास्ति नापि तादर्थ्यचतुर्थी अग्रे पठिष्यते तस्याः अपि अत्र प्रवृत्तिः नास्ति क्रुधद्रुहोः अकर्मकत्वात् न हरेः कर्मत्वम् इति तत्र उक्तम्
अतः शेषषष्ठ्यां प्राप्तायां वाचनिकं कर्मत्वं शेषषष्ठ्यां प्राप्तायाम् अत्र वाचनिकं कर्मत्वं भवति। तद् अपि प्रबाध्य प्रकृते तदेव न वाचनिकत्वं नाम कर्मत्वं विधीयते अत्र अत्र किम् उच्यते विधानसामर्थ्यात् कर्मत्वं विधीयते अत्र इति भावः। अतः प्रकृते क्रूरम् अभिक्रुध्यति अभिद्रुह्यति इत्युच्यते। नाम क्रूरः यः वर्तते एवं खलु तं प्रति कोपं करोति इति भावः। क्रूरः यः वर्तते तं प्रति कोपं करोति इत्येव च अर्थः अभिद्रुह्यति इत्यस्यापि नाम द्रोहविशेषं करोति इति। अतः सोपसृष्टयोः अनयोः योगे सति यं प्रति कोपः भवति सः तत्र कर्मसंज्ञकः भवति, सम्प्रदानसंज्ञकस्तु न भवति इति भावः। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते राधीक्ष्योः व्याख्याता इङ्गितं करोति, मूले द्रष्टव्यं राधीक्ष्योर्यस्य विप्रश्नः इति। तत्र राधिश्च ईक्षिश्च राधीक्षी तयोः राधीक्ष्योः इति तत्र उच्यते। विप्रश्नः विशिष्टः प्रश्नः अथवा विविधः प्रश्नः विप्रश्नः एवं खलु तत्र एवम् उच्यते। तत्र विविधः प्रश्नः विप्रश्नः इत्येव वक्तव्यम्। उदाहरणे इतोपि स्पष्टता भविष्यति। कारके इति अधिकारः वर्तते, कर्मणा यमभिप्रैति सम्प्रदानम् इत्यतः सम्प्रदानम् इति च अनुवर्तते। ततः सूत्रार्थः उच्यते यदीय इति मूले अवलोक्यते। तत्र कथयति एतयोः कारकं सम्प्रदानं स्यात्। राध इति धातुः ईक्ष इति च धातुः राधसंसिद्ध्यर्थे भवति धातुः। ईक्ष इति च प्रेक्षणार्थे नैव ईक्ष इति दर्शनार्थे भवति एवं खलु। अतः अनयोः तत्र कारकं यद्भवति तत् सम्प्रदानसंज्ञं भवति एवं खलु इत्यस्ति। यदीयः विविधः प्रश्नः क्रियते इत्युच्यते। नाम यदीयः विविधः प्रश्नः क्रियते, यस्य इदं यदीयम् अथवा यस्य अयं यदीयः एवं खलु। यस्य विषये विविधः प्रश्नः क्रियते तस्य सम्प्रदानसंज्ञा भवति। तत्र उदाह्रियते यद्विषयक इत्यर्थः नैव आदौ कथयति यद्विषयक इत्यर्थः कथयति विप्रश्न इत्येतद् व्याचष्टे विविधः प्रश्नः इति नाम अनेकप्रकारकः प्रश्नः इति एवं खलु। कथयति कृष्णाय राध्यति ईक्षते वा पृष्टो गर्गः शुभाशुभं पर्यालोचयति इत्यर्थः एवं खलु इति अस्ति कश्चन विशेषः। नाम गर्गः कश्चन ऋषिः एवं खलु। अतः तदेव नाम अत्र गर्गः यः वर्तते तस्य कृते पृच्छति यशोदा वा अथवा कृष्णस्य पिता वा नाम अस्य एषः किं कुर्यात् यद् एतेन अस्य शुभं स्यात्
किन्न कुर्यात् यद् एतेन अस्य अशुभं न स्यात् इति सर्वेपि पृच्छन्ति खलु। राजपुरोहितः अथवा गुरुः विद्वान् भवति यः, तस्य सविधे पृच्छन्ति खलु, एवं खलु। अतः कृष्णाय राध्यति, कृष्णाय ईक्षते। तर्हि विप्रश्नः कः अस्ति अत्र? विप्रश्नः कृष्णः। तस्य सम्प्रदानसंज्ञा भवति, तत्र चतुर्थी विभक्तिः भवति। सम्यक्। पृष्टः गर्गः शुभः शुभं पर्यालोचयति इत्यर्थः उक्तं। गर्गः नाम ज्योतिश्शास्त्रविद् ऋषिविशेषः। सः कृष्णाय राध्यति ईक्षते वा इत्यन्वयः। राधसंसिद्धौ ईक्षदर्शने इह तु प्रश्नविषयशुभाशुभपर्यालोचनमर्थः। यस्य विप्रश्नः इति लिङ्गात् तदाह शुभः शुभं पर्यालोचयेत् इत्यर्थः इति कथयति। अत्र शुभस्य अशुभस्य च प्रश्नविषयस्य धात्वर्थोपसङ्ग्रहात् अकर्मकौ एतौ कौ राध अपि च ईक्ष इति एतद्धातुद्वयम् कथयति। अतएव राध्यति इति शन्नुपपद्यते। अन्यथा राधो कर्मकात् इति धातुपाठे कश्चन नियमः वर्तते। राधो कर्मकात् इति नियमात् श्यन्न स्यात्। कर्मकात् राधधातोः श्यन् प्रत्ययः न भवति इति धातुपाठे कश्चन नियमः अग्रे वक्ष्यते। एवञ्च किं कृष्णस्य शुभम् अशुभं वा इति पृष्टः गर्गः कृष्णविषयकं शुभाशुभं पर्यालोचयेत् इत्यर्थः। कृष्णस्य सम्प्रदानत्वं षष्ठ्यपवादः। षष्ठी तत्र प्राप्ता भवति, सम्बन्धषष्ठी, परन्तु सम्प्रदानत्वम् अत्र विधीयते इति। एवं खलु। नाम ज्योतिषशास्त्रज्ञः कालज्ञः भवति खलु, कालगणनां जानाति। सः अस्य जन्म कदा जातं तत् जन्मसमयं गृहीत्वा ततः परं एतावन्ति वर्षाणि यावत् एतेन ब्रह्मचर्यमाचरणीयं, विद्याभ्यासः कर्तव्यः, ततः परमस्य पाणिग्रहणसंस्कारः अस्मिन् वर्षे भविष्यति। एवं रीत्या भवन्तः अस्य सर्वं जीवनं चालयिष्यन्ति, समये गुरुकुलं प्रेषयिष्यन्ति, समये अस्य सर्वविधविद्याभ्यासादिकं करिष्यन्ति चेत् सर्वविधं शुभमेव। अतो विपरीतं कुर्वन्ति, शास्त्रसम्मतं यद् नास्ति तत् कुर्वन्ति चेत् अस्य अशुभम् इत्येव इति अत्र काचित् व्याख्या कर्तुं शक्यते। किञ्च प्रकारान्तरेण फलितज्योतिषकर्तारः ये सन्ति ते प्रकृते तत्र नाम ते समाजे एतद् फलकथनं कुर्वन्ति खलु। नाम अस्य शनिग्रहाचारः, राहुग्रहाचारः अथवा अमुकग्रहाचारः सम्यक् नास्ति, अतः अयं कालः अस्य शुभः वर्तते, अयं कालः अशुभः वर्तते इति खलु कथयन्ति। अतः तादृशः विप्रश्नः प्रकृते कृष्णः वर्तते। नाम यन्निमित्तीकृत्य प्रश्नः, विविधः प्रश्नः क्रियते, सः विप्रश्नः भवति। परन्तु तत्र राध अपि च ईक्ष इति एतद्धातुद्वययोगे सः विप्रश्नः सम्प्रदानसंज्ञकः भवति। अतः तत्र चतुर्थी विभक्तिः भवति खलु। अत्र काशिकाकारः कथयति राधेः ईक्षेश्च कारकं सम्प्रदानसंज्ञं भवति। कीदृशं? यस्य विप्रश्नः, विविधः प्रश्नः विप्रश्नः, सः कः भवति? यः शुभाशुभं पृच्छ्यते, यस्य शुभाशुभं पृच्छ्यते, नाम कृष्णस्य शुभाशुभं पृच्छ्यते। देवदत्ताय राध्यति, देवदत्ताय ईक्षते इति काशिकाकारः कथयति। नैमित्तिकः पृष्टः सन् देवदत्तस्य दैवं पर्यालोचयति इत्यर्थः। नैमित्तिकः पृष्टः सन् तस्य दैवं कथं वर्तते इति काशिकायाम् उच्यते।
दैवं नाम तदेव तत्र उद्यमः साहसः धैर्यञ्च इत्यादि षड्गुणाः उच्यन्ते खलु। सः यद् करिष्यति देवः तत्र सहायकृत् इति उच्यते खलु। अतः तादृशं शुभाशुभपर्यालोचनं पिता वा माता वा कश्चन ज्योतिषविद् वा अन्यो वा सर्वेपि विचारयितुं शक्यन्ते। पठिष्यति, उत्तमानि कर्माणि करिष्यति यदि, तर्हि नूनमेव देवोऽपि सहायकृत् भवति, अन्यथा देवोऽपि सहायकृत् न भवति इति। अतः फलितज्योतिषिकस्य विषये काशिका कृता यद्यपि चर्चा न कृता वर्तते, सः तु एतावदेव कथयति, नैमित्तिकः पृष्टः सन्, निमित्तम् अस्य अस्ति, सः नैमित्तिकः, सः कः, कश्चन तत्र गुरुः आचार्यः देवदत्तस्य तस्य दैवस्य पर्यालोचनं करोति इति। अतः विविधः प्रश्नः यम् आदाय क्रियते, यस्य शुभाशुभं पृच्छ्यते सः विप्रश्नः भवति इत्युच्यते। अपि च महाभाष्यग्रन्थे इदं सूत्रं न व्याख्यातं वर्तते, एवं खलु। अतः काशिका कृता, कौमुदी कृता च अत्र फलितज्योतिषेण सह सम्बन्धः उपस्थापितः वर्तते, एवं खलु। तत्र विप्रश्नः यस्य विषये उच्यते तत्र तु नाम तस्य शुभाशुभकथनं फलितविद्याद्योतकं जन्माङ्गपत्रं दृष्ट्वैव कर्तुं शक्यते इति नास्ति। सामान्यतया गृहस्य सामान्यजनः अपि वक्तुं शक्नोति, भोः श्रमं करिष्यति, परिश्रमं करिष्यति, धर्मे न्याय्ये च मार्गे प्रचलिष्यति यदि, तर्हि तव सर्वदा शुभमेव। तथापि अशुभं त्वया सह जायते यदि, तर्हि तव कर्मणामेव तत्फलम्। अथवा अधुना अस्मिन् जीवने त्वया सह सर्वम् अशुभं, त्वया किमपि पापकर्म न कृतं चेदपि त्वया सह अशुभं जायमानं वर्तते, तर्हि अस्मिन् जन्मनि त्वया यत् शुभम् अर्जितं तद् अग्रिमजन्मनि त्वया पुण्यत्वेन लप्स्यते नूनमेव। कदाचित् मोक्षभाक् अपि भवान् स्यात्, एवं खलु। अतः ज्योतिषिकत्वेन अत्र पृष्टः गर्गः शुभाशुभं पर्यालोचति इति कौमुदीकार्यस्य तत्र मतं वर्तते। काशिकायां तु सामान्येन उक्तं, भाष्ये इदं सूत्रं न व्याख्यातं वर्तते। भवतु अग्रे अस्मिन् सूत्रे एतावानेव विशेषो भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। अग्रे च भवति सूत्रम् एवं, तत्र प्रत्याङ्भ्याम् इति व्याख्याता इङ्गितं करोति, अस्माभिः मूले द्रष्टव्यं। प्रत्याङ्भ्यां शुभः पूर्वस्य कर्ता इति। प्रति च आङ् च प्रत्याङ्, ताभ्यां प्रत्याङ्भ्यां, सम्यक् इति पञ्चमी विभक्तेः द्विवचनान्तम् इदं पदं भवति। शुभः इति षष्ठ्यन्तं वर्तते, षष्ठीविभक्तेः एकवचनान्तं वर्तते। पूर्वस्य इति अपि षष्ठ्यन्तं वर्तते, कर्ता इति च प्रथमान्तं पदं भवति। प्रकृते कारके इति अधिकारस्तु अस्ति एव। ततः कर्मणायमभिप्रैतिसम्प्रदानम् इत्यस्मात् सूत्रात् सम्प्रदानम् इत्यस्य अनुवर्तनमपि भवत्येव। व्याख्याता कथयति, प्रत्याङ्भ्याम् इति दिग्योगे पञ्चमी, नाम प्रति आङ् इति आभ्यां परतः इति। सम्यक्। परस्य इत्यध्याहार्यं श्वः इत्यस्य विशेषणं, नाम परस्य इति अत्र
अध्याहृत्य वक्तव्यं। कुतः? दिग्योगपञ्चमी अस्ति खलु, अतः दिग्योगपञ्चमी विधायकं सूत्रं पूर्वमपि उक्तमस्ति, अग्रे पठिष्यते, नाम अस्मिन् प्रकरणे एव पठिष्यते। अन्यारादिदर्थे दिक्शब्दाञ्चुत्पदाजाः युक्ते इत्यत्र पठिष्यते। सम्यक्। अतः श्रुवः इत्यस्य विशेषणं भवति श्रुश्रवणे इति तत्र धातुः भवति। इह तु प्रेरणापूर्वकाभ्युपगमे वर्तते। नाम प्रेरणापूर्वकं यद् अभ्युपगमः, प्रेरणापूर्वकः यः अभ्युपगमः वर्तते, तस्मिन् अर्थे अयं शु इति धातुः भवति इति। सम्यक्। ततः पूर्वशब्दः प्रेरणात्मकव्यापारं परामृशति। प्रेरणात्मकक्रिया या वर्तते तं परामृशति, नाम तस्य परामर्शं ददाति। कः? पूर्वशब्दः। तत् सूत्रार्थम् उदाहरणं च दृष्ट्वा इतोपि विस्तरेण अत्र अस्माकं स्पष्टीकरणं भविष्यति। कथयति तदाह आभ्यामित्यादिना। तत्र मूले दृष्टं आभ्यां परस्य शृणोतेर्योगे पूर्वस्य प्रवर्तनारूपस्य व्यापारस्य कर्ता संप्रदानं स्यात्। आभ्याम्, आभ्यां नाम प्रत्याङ्भ्यां परस्य शृणोतेर्योगे, नाम शु धातोः यदि योगः भवति, नाम प्रति एतद् अस्माद् उपसर्गात् परतः शु धातुः अपेक्षितः, अथवा आङ् एतस्मात् परतः शु धातोः प्रयोगः अपेक्षितः। शृणोतेर्प्रयोगे पूर्वस्य प्रवर्तनारूपस्य, पूर्वं प्रवृत्तं वर्तते यत् कर्म, कार्यम् अथवा क्रिया अथवा व्यापारः, तस्य कर्ता सम्प्रदानसंज्ञः स्यात्। व्याख्यातः पूर्वस्येति, पूर्वस्य इत्यस्य व्याख्यानं किं? प्रवर्तनारूपस्य। पूर्वस्य अर्थात् प्रवर्तनारूपस्य, मूले पूर्वस्य अर्थात् प्रवर्तनारूपस्य। पूर्वं प्रवृत्तं यत् तस्य प्रेरणारूपस्य इत्यर्थः। प्रत्याङ्भ्याम् इत्यनेन समुदिताभ्यां परस्य नार्थो विवक्षितः। प्रति आङ् इति अनयोः द्वयोः अपि सङ्घातः अपेक्षितः शु धातोः पूर्वम् इति एतादृशः अर्थस्तु अत्र न विवक्षितः वर्तते। कथयति किन्तु प्रत्येकम् एव तयोः निमित्तत्वं, नाम प्रत्येकं नाम एकस्मिन् समये एकः, अपरस्मिन् समये अपरः। कथयति अन्यथा अभिनिविशश्च इतिवत् प्रत्याङ्श्रुवः इत्येव ब्रूयात् इति अभिप्रेत्य उदाहरति। नाम तदेव अभिनिविशश्च इत्यपेक्षया प्रत्याङ्श्रुवः इत्येव कथयति स्म। अतः एतम् अभिप्रायं पुरस्कृत्यैव उदाहरणं प्रस्तौति। उदाहरणं वर्तते एवं: विप्राय गां प्रतिशृणोति आशृणोति वा इत्युक्तम्। तत्र एतेन सूत्रेण विप्रः यः वर्तते तस्य सम्प्रदानसंज्ञा भवति। उक्तं खलु आभ्यां परस्य शृणोतेः योगे पूर्वस्य प्रवर्तनारूपस्य व्यापारस्य कर्ता सम्प्रदानं स्यात्। तत्र एकेन वाक्येन एव उदाहरणद्वयमपि उक्तं वर्तते। विप्रायगां प्रतिशृणोति इत्येकं, विप्रायगाम् आशृणोति इति च अपरम् उदाहरणम् अत्र भवति। व्याख्यातः कथयति अत्र प्रतिपूर्वक आङ्पूर्वकश्च, प्रतिपूर्वकः आङ्पूर्वकश्च शु धातुः प्रेरणापूर्वकाभ्युपगमे वर्तते इति। एवं खलु। ततश्च प्रवर्तितः प्रतिजानीते, प्रवर्तितः प्रतिजाना नाम प्रतिज्ञां करोति, प्रतिजानीते अर्थात् प्रतिज्ञां करोति इति लभ्यते। केन प्रवर्तितः इत्याकाङ्क्षायां विप्रः कर्तृत्वेन अन्वेति। विप्रः अत्र कर्ता कर्तृत्वेन अन्वेति, नाम सम्बन्धम् अर्हति अथवा सम्बन्धः वर्तते।
तत्र विप्रस्य प्रेरणाकर्तृत्वात् सम्प्रदानत्वं कर्तृतृतीयापवादः इत्यभिप्रेत्य आह विप्रेण इति मूले उक्तं खलु। विप्रेण मह्यं देहि इति प्रवर्तितः तं प्रति जानीते। केनचन विप्रेण मम कृते ददातु इत्येवं रीत्या कश्चन प्रवर्तितः तं प्रति जानीते इति अर्थः वाक्यस्य भवति। विप्रायगां प्रतिशृणोति, विप्रायगाम् आशृणोति, एवं खलु। नाम विप्रः यः वर्तते तस्य कृते गां ददामि इति प्रतिज्ञां करोति इति अर्थः भवति। विप्रेण मह्यं देहि इति प्रवर्तितः, नाम कश्चन जनः, कश्चन यजमानः अथवा कश्चन दानी मह्यं देहि एवं रीत्या प्रवर्तितः, अतः ददामि एवं रीत्या प्रतिज्ञां यः स्वीकरोति, एवं खलु। तादृशसन्दर्भे प्रकृते प्रत्याङ्भ्यां शुवः प्रति आङ् उपसर्गपूर्वकात् शु धातोः पूर्वप्रवर्तनारूपस्य व्यापारस्य यः कर्ता सः सम्प्रदानं भवति। व्याख्याता कथयति विप्रेणेति अग्रे कथयति मह्यं गवादिद्रव्यं देहि इति विप्रेण पृष्टः सन् देवदत्तः तुभ्यं ददामि इति अभ्युपगच्छति इति योजना। एवं रीत्या प्रतिज्ञां स्वीकरोति इति योजना। नाम एवम् अर्थः अत्र ज्ञेयः अस्य उदाहरणस्य इति भावः, एवं खलु। ततः कथयति अन्यत् अपरस्मिन् उदाहरणे अपि एवमेव चिन्तनीयम्। आशृणोति, विप्रायगाम् आशृणोति, तर्हि तदेव अत्र पूर्वस्य कर्ता, नाम पूर्वस्य प्रवर्तनारूपस्य व्यापारस्य कर्ता विप्रः भवति, येन च तत्र प्रेरितः सः कः देवदत्तः किं निमित्तं गां ददातु इत्येतन्निमित्तं प्रेरितः, अतः तस्य सम्प्रदानसंज्ञा भवति। अतः पूर्वप्रवर्तनारूपः व्यापारः प्रकृते कः च तस्य कर्ता इति अनयोः द्वयोः विषययोः स्पष्टता अत्र नितान्तम् अपेक्षिता। तत एव अत्र अर्थावगमनम् अस्माभिः कर्तुं शक्यते, अथवा सूत्रस्य प्रवृत्तिः अस्माभिः कर्तुं शक्यते। सम्यक् इति कश्चन विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं भवति व्याख्याता कथयति अनुप्रतिग्रहणश्च, मूले तदेव अनुप्रतिग्रहणश्च इत्येव। अनुप्रतिग्रहणः इति तत्र षष्ठीविभक्तेः एकवचनान्तम् इदं पदं भवति। च नैव अनुप्रति इति पृथक् पदम् अस्ति, गृणः इति पृथक् पदं वर्तते, च इति च पृथक् पदं वर्तते। तत्र अनुप्रति, अनुश्च प्रतिश्च अनुप्रति, ताभ्याम् अनुप्रतिभ्याम् इति अनुप्रति इत्यत्र पञ्चमी विभक्तिः भवति। पञ्चमी न लुप्तपञ्चमीकं पदम् इदं भवति अनुप्रति इति, एवं खलु। व्याख्याता कथयति पूर्वस्य कर्ता इत्यनुवर्तते, नाम प्रत्याङ्व्यां शुवः पूर्वस्य कर्ता इत्यस्मात् सूत्रात् पूर्वस्य कर्ता इति अत्र अनुवृत्त्या लभ्यते। तर्हि
गृशब्दे इत्यस्य श्नान्तस्य अनुकरणशब्दात् गृणः इति षष्ठी, नाम गृणः इति षष्ठी विभक्तिः भवति इति। एवं खलु कथयति अत्र गृधातुः शंसुतृकर्मके शंसनविषयकप्रोत्साहने वर्तते। शंसुतृकर्म नाम शंसनम् अथवा स्तुतिं यः करोति स्तोता तस्य कर्म, स्तोता कर्म यस्य शंसिता कर्म यस्य तत् शंसितृकर्मकं तादृशं शंसितृकर्मके शंसनविषयकप्रोत्साहने वर्तते। कः? गृधातुः। तत्र पूर्वव्यापारस्य शंसनस्य कर्ता सम्प्रदानम् इत्यर्थः। तदा आभ्याम् इति। सूत्रार्थः उक्तः खलु। आभ्याम्, आभ्यां नाम अनुप्रतिभ्यां। व्याख्याता कथयति पूर्वसूत्रे प्रत्याङ्भ्याम् इति द्विवचननिर्देशबलात् प्रत्येकम् एव धातुसम्बन्धावधारणात् तत्साहचर्यात् इहपि प्रत्येकं धातुसम्बन्धः इति अभिप्रेत्य उदाहरति इति। अनुगृणाति प्रतिगृणाति इति पृथक्तया अत्र विग्रहः कर्तव्यः। तत्र गृणः इति षष्ठ्यन्तं पृथक्तया उक्तम् इति कृत्वा अनुप्रति इति पृथक् एकं पदम् अत्र लुप्तपञ्चमीकं द्रष्टव्यम्। अनुप्रतिभ्यां पञ्चम्याः तत्र लुक् वर्तते इत्यपि कैश्चित् उच्यते। कथयति प्रत्याङ्भ्याम् इति गतसूत्रे वर्तते खलु, तद्वद् अत्रापि अनुप्रतिभ्याम् इति वर्तते, परन्तु पञ्चमी लुप्ता वर्तते इति भावः। अतः प्राक्तनसूत्रे यथा अर्थः स्वीकृतः अनु एतस्मात् परतः शुभः इत्यस्य यः पूर्वप्रवर्तनारूपस्य कर्ता, अपि च प्रति इति उपसर्गात् परतः आङ् इति उपसर्गात् परतः यः श्रुधातुः तस्य व्यापारस्य प्रवर्तनारूपस्य पूर्वस्य प्रवर्तनारूपस्य व्यापारस्य कर्ता, तद्वद् अत्रापि अर्थः द्रष्टव्यः। नाम अनु उपसर्गपूर्वकः यः गृधातुः अथवा प्रति उपसर्गपूर्वकः यः गृधातुः तस्य पूर्वं प्रवृत्तस्य प्रवर्तनारूपस्य व्यापारस्य कर्ता सम्प्रदानसंज्ञकः भवति इति मूले उक्तं खलु। आभ्यां गृणातेः नाम गृर्निगरणे इति यः धातुः वर्तते सः अत्र ग्राह्यः इति उक्तमेव। गृणातेः कारकं पूर्वव्यापारस्य कर्मभूतम् उक्तसंज्ञं क्षन्तव्यं, पूर्वव्यापारस्य कर्तृभूतम् उक्तसंज्ञं स्यात्, नाम सम्प्रदानसंज्ञं भवति इति उच्यते। होत्रे अनुगृणाति प्रतिगृणाति वा इति मूले उक्तं खलु। ऊर्ध्वः होतारं प्रोत्साहितं करोति। कथयति होता प्रथमम् इति मूले पश्यन्तु। होता प्रथमं शंसति तम् अध्वर्युः प्रोत्साहयति इत्यर्थः इति। होता प्रथमं स्तुतिं करोति, परन्तु अध्वर्युः तं प्रोत्साहयति। व्याख्याता कथयति शंसितारं होतारम् उत्तरोत्तरशंसनविषये प्रोत्साहयति यावत् इति। नाम इतोपि स्तुतिं करोतु इति प्रोत्साहयति तम्। अतः गृणातेः नाम अनु प्रति इति उपसर्गद्वयपूर्वकात् गृणातेः कारकं पूर्वव्यापारस्य कर्तृभूतं, नाम पूर्वं शंसनरूपः यः व्यापारः तस्य व्यापारस्य कर्तृभूतः यः वर्तते कः? होता एव, तस्य सम्प्रदानसंज्ञा भवति। अतः होत्रे अनुगृणाति, होत्रे प्रतिगृणाति वा इति अर्थः तत्र भवति। कथयति ओथमोदैव इति
प्रतिकरमन्त्रः वेदे उच्यते नाम इति प्रतिकरमन्त्रः वर्तते। ओ इति सम्बोधने मोदै इति लोट् उत्तमपुरुषस्य एकवचनं, व इति एवकारार्थे, हे होतः अथ त्वदीयशंसनानन्तरं तुष्याम्येव इति तदर्थः। कस्य? ओथमोदैव। प्रोत्सने होतुः कर्मत्वं प्राप्तम्। एवं खलु। पूर्वव्यापारशंसनं प्रति कर्तृत्वात् होतुः सम्प्रदानत्वम् एतेन सूत्रेण विधीयते इति भावः। अतः अत्रापि तदेव, नाम पूर्वव्यापारः कः, तस्य च कर्तृभूतं तत्र कथं भवति, तत्र होता कर्ता पूर्वव्यापारस्य नाम पूर्वं प्रवृत्तस्य शंसनव्यापारस्य कर्ता कथं भवति इति विषयः बुद्धौ अत्र स्पष्टतया स्थापनीयः। ततः अग्रिमस्य विषयस्यापि स्पष्टता अत्र जायते। नाम सूत्रस्य प्रवृत्तिः नाम सम्प्रदानत्वम् अत्र होतुः भवति, अतः सम्प्रदानत्वात् चतुर्थी विभक्तिः भवति इति विषयः पूर्णतया स्पष्टतां गच्छति इति भावः। सम्यक् इति अस्ति कश्चन विशेषः अस्मिन् सूत्रे। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः, अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते, व्याख्याता इङ्गितं करोति, परिक्रयणे, मूले द्रष्टव्यं। परिक्रयणे सम्प्रदानमन्यतरस्याम् इत्यस्ति। तत्र परिक्रयणे इति सप्तमी विभक्तेः एकवचनं भवति। सम्प्रदानम् इति प्रथमान्तं भवति। अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति। सप्तमी विभक्तिप्रतिरूपकम् अव्ययं भवति। प्रकृते कारके इत्यस्य अधिकारः अस्ति, किञ्च तत्र सम्प्रदानं विकल्पेन भवति इति साक्षात् उक्तमेव अस्ति। सूत्रार्थः द्रष्टव्यः। नियतकालमिति नाम आदौ किं नाम परिक्रयणम् इति कथयति। नियतकालं भृत्या स्वीकरणं परिक्रयणम्। एवं खलु। भृत्या नाम भृतिद्वारा, भृतिकर्मद्वारा नियतकालं भृत्या नाम नियतकालम् अथवा नियते कस्मिंश्चित् काले स्वीक्रियते, तत्परिक्रयणं भवति। व्याख्याता अत्र इतोपि सरलतया स्पष्टीकरणं कुर्वन्नस्ति। कथयति, तुभ्यम् एतावद् वेतनं दीयते भोः, कथयति तुभ्यम् एतावत् वेतनं दीयते, तद् गृह्णन् एतावन्तं कालं त्वं मम कर्मकरो भव इति एवं परिमितकालं भृत्या स्वीकरणं, नाम भृत्या कस्यचित् स्वीकरणं, कार्यार्थं कस्यचित् जनस्य स्वीकरणं परिक्रयणमित्यर्थः इत्युच्यते। साधकतमम् इत्यनुवर्तते, नाम साधकतमं करणम् इत्यस्मात् साधकतमम् इत्यनुवर्तते, तदाह तस्मिन् साधकतमम् इति मूले उक्तं खलु। तस्मिन् साधकतमं कारकं सम्प्रदानसंज्ञं वा स्यात्, विकल्पेन सम्प्रदानसंज्ञा भवति इति। सम्प्रदानत्वाभावे करणसंज्ञा इति तत्र उक्तम्। अग्रे अत्र उदाहरणचर्चा, अपि च अत्र यद् वार्तिकम् अस्ति तद् वार्तिकसन्दर्भे वयं
अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंहार्यते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे एषः त्रयोविंशतितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवत्।